अभीप्सितं सुखं कथं लभ्यते इत्यजानन् लोकः बम्भ्रमीति। तदानीं शास्त्रं मातेव हितं वत्ति धर्मं चर इति। तस्य अभिप्रायः धर्मस्य अव्यभिचारि भवति सुखं, यत्र धर्मः तत्र सुखं भवति। अनेन एतदपि उक्तं भवति यत्र अधर्मः तत्र दुःखमपि तथैव भवति, अव्यभिचरितैव भवति। अत एव चोदनालक्षणोऽर्थो धर्मः इत्यादिषु अर्थशब्दः साध्यमस्ति। एवञ्च सर्वैः धर्मोऽनुष्ठेयः अधर्मश्च त्याज्यः इति शास्त्रस्य परमं तात्पर्यं पूर्वकाण्डस्य अत्रैव विद्यते। तत्र धर्मस्य अन्ततो गत्वा फलं किं? सत्याभिसन्धिरेव फलमस्ति। अधर्म अनुष्ठानेन किं भवति? अनृताभिनिवेशः भवति। अधर्मानुष्ठानेन अनृताभिनिवेशः। एवञ्च भगवता अनृताभिनिवेशेन सर्वेषां दुःखं भवति इति कृत्वा स च त्याज्यतया। अत्र तु सत्याभिसन्धिः निरतिशयानन्द अवाप्त्यै भवति इति कृत्वा धर्मस्य अनुष्ठेयतया विधानं। अत्र यत् तत्त्वं शास्त्रमुपदिशति तदेव तत्त्वं कदाचित् कथामुखेनाभिरुच्यते। कथामुखेन उक्तौ बाला अपि अवश्यम् अधिगन्तुं प्रभवन्ति इति तेषाम् आशयः। एतदेव साहित्यशास्त्रकारैः यद्वेदात् प्रभुसंहिता इत्यादिना आरब्धमस्ति। अत्र कान्तासंहितयोपदेशे इत्यादिना पुराणादिभिः प्रायः रामायणस्य काव्यत्वमस्त्येव, अन्यत्रापि एतादृशविधत्वं स्वीकृत्य पुराणेषु इदं वर्णनमस्ति। धर्मः कथमुत्पन्नः, अधर्मः कथमुत्पन्नः इत्यादि व्याख्यानमस्ति। धर्मः भगवतः वक्षोजादुत्पन्नः इति विद्यते, पृष्ठतः अधर्मः समुत्पन्नः। तत्र धर्मस्य 13 भार्याः समुपवर्णिताः, अधर्मस्य एकैव भार्या विद्यते। वस्तुतः तासां 13 13 पुत्राः वर्णिताः। अत्र भार्याशब्देन विवक्षितोऽर्थः धर्मस्य अव्यभिचारिसहचरित्वमेव। तत्र ते प्रायः दैवीसम्पदि विद्यमाना एव पदार्थाः वर्णिताः सन्ति। अत्र अधर्मस्य सन्ताने सर्वेपि आसुरीसम्पदि विद्यमाना एव पदार्थाः। एवञ्च कथामुखेन स एव प्रस्तुतः विद्यते। तत्र 13 सन्ति: श्रद्धा, मैत्री, दया, शान्तिः, तुष्टिः, पुष्टिः, क्रिया, उन्नतिः, बुद्धिः, मेधा, तितिक्षा, ह्रीः, मूर्तिः इति। तेषामपि पुत्राः सन्ति: शुभ, प्रसाद, अभय, सुख। अत्र मुत् इति मुदम् इत्यर्थः। तत्र स्मयः, योगः, अर्थः, स्मृतिः, क्षेमः, प्रश्रयः इत्यादिना अभयं सत्त्वसंशुद्धिर्ज्ञानयोगव्यवस्थितगीतायां या दैवी सम्पदुक्ता सैव अत्र उपवर्णिता विद्यते। अधर्मस्य मृषा भार्या विद्यते। मृषा नाम मिथ्या इत्येव अर्थः। अत्र तत्र सन्ततिः विद्यते: दम्भः, माया, लोभः, निकृतिः इति शाठ्यं, तथा क्रोधः, कलिः, हिंसा, दुरुक्तिः, तत्र भयः, मृत्युः, निरयः, यातना। एतत् सर्वं दम्भोदर्पोऽभिमानश्च इत्यादिना या आसुरी सम्पदुपवर्णिता सैव विद्यते। एवञ्च किं संवृत्तं धर्मानुष्ठानेन दैवी सम्पत्, अधर्मानुष्ठानेन आसुरी सम्पत्। अत्र दैवी सम्पदि अत्र जीवन्मुक्तलक्षणेषु भगवद्गीतासु यदुक्तं जीवन्मुक्तानां यानि लक्षणानि उक्तानि
तान्येव मुमुक्षूणां साधनान्यपि भवन्ति। एवञ्च सर्वदैव दैवी सम्पद् अस्माभिः अभ्यस्तव्या विद्यते। तदर्थं पूर्वं धर्मः अनुष्ठेयः विद्यते। अनेन सत्यानुसन्धिः भवति। मिथ्यात्वनिश्चयं विना कदापि निर्दशयानन्दः न भवति। एवञ्च अधर्मस्याद्यो भवति। अत्र मिथ्याशब्दः लोके प्रायः द्विविधो दृश्यते। यः सर्वथैव नास्ति, अत्र कूर्मं रोमाणि, तत्र शशिविषाणम् इत्यादि, तत्रापि मिथ्याशब्दः लोके तत्र प्रयुज्यते। तत्र कदाचित् भाष्यकाराः अपि यद्यपि इत्यादि भाष्ये अध्यासो मिथ्येति भवितुर्युक्तं, तत्र मिथ्याशब्दः एतैः पारिभाषिकस्तु नास्ति। उत्तरत्र वदन्ति अत्र मिथ्या इत्यत्र मिथ्याज्ञाननिमित्तः इत्यत्र मिथ्याशब्दः न अपन्नवचनः नृत्यचिन्तामहः इति वदति। तत्र अन्यैः निरुपाक्षत्वं निस्वरूपत्वम् इत्यादिकं यदुच्यते तत्सर्वम् अधुना अस्माभिः खण्डनाय नानुद्यते, तत्र न प्रवर्तते। एकं वचनं काव्येष्वपि तथा अन्यत्र बहुषु स्थलेषु दृश्यते। साङ्ख्यभाष्यादिभिरपि उद्धृतमस्ति। तेषां स्वीयं वचनं नास्ति। यदसद्भासमानं तन्मिथ्या स्वाप्नगजादिवत्। यदसद्भासमानं तन्मिथ्या स्वाप्नगजादिवत् इत्यनेन अस्मदभिप्रेतमिथ्याशब्दार्थ एव तैरुपवर्णितः। एवञ्च सोऽपि लोके प्रयोगे एव विद्यते इति आचार्यवादीः केवलं पारिभाषिकमिदं नास्ति। अत्र साम्प्रतं द्वित्रैः उदाहरणैः इदं दृश्यते। आचार्यवादानां व्याख्याने